प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकंपया इक्षुसारस्रवन्तेव यन्मूर्त्या शङ्करायितम्। अस्मिन् दिने वयम् अलौकिकसन्निकर्षः इति विषये किञ्चित् शास्त्रीयपद्धत्या पश्यामः। प्रत्यक्षं तावत् इन्द्रियसन्निकर्षेण भवति। इन्द्रियसन्निकर्षः लौकिक अलौकिकभेदेन द्विविधः भवति। यथा चक्षुरादिना प्रत्यक्षं जायते तत्र पुरोवर्तिना द्रव्येण चक्षुषः संयोगः सन्निकर्षः, द्रव्ये वर्तमानेन रूपादिगुणेन संयुक्त समवायः सन्निकर्षः। एवं रूपे वर्तमानेन रूपत्वेन चक्षुषः संयुक्त समवेत समवाय सन्निकर्षः इति रीत्या षोढ लौकिक सन्निकर्षः विभक्तः। तेन सन्निकर्षेण तस्य तस्य लौकिक प्रत्यक्षं जायते। तद्वत् चक्षुरादिना अलौकिक सन्निकर्षेण अपि प्रत्यक्षं जायते। यथा चक्षुसंयोगेन कश्चन घटः प्रत्यक्षीकृतः चेत् तत्र वर्तमानेन घटत्वेन तस्य घटत्वस्य आश्रयाः निखिल घटाः प्रत्यक्षाः भवन्ति। तस्य प्रत्यक्षस्य आकारः घटाः इति। घटत्वेन रूपेण निखिल घटानां यत् प्रत्यक्षं भवति तत्र निखिल घटान्तर्गतेषु दूर देशवर्तिषु अतीतेषु अनागतेषु च घटेषु चक्षुसंयोगः इति यः लौकिक सन्निकर्षः सः नास्त्येव। तर्हि चक्षुसंयोगेन निखिल घटानां प्रत्यक्षं भवति इति अस्माभिः वक्तुं न शक्यते। अतः तत्र अलौकिक सन्निकर्षः स्वीक्रियते। अयम् अलौकिक सन्निकर्षः कतिविधः? त्रिविधः इति नैयायिकाः। सन्निकर्षस्य प्रत्यासक्तिः इति अपि नाम। सामान्यलक्षणा प्रत्यासक्तिः, ज्ञानलक्षणा प्रत्यासक्तिः, योगज प्रत्यासक्तिः इति प्रत्यासक्तित्रयम् अत्र अंगीकृतं वर्तते। आशयः एवं भवति। नैयायिकमते एवं अलौकिक सन्निकर्षत्रयं स्वीक्रियते। वयम् इदानीं
येषां सन्निकर्षाणां स्वरूपं किंचित् पश्यामः। सामान्य लक्षण प्रत्यासक्तिः, प्रथमा प्रत्यासक्तिः। लक्षणं नाम स्वरूपं, सामान्यं लक्षणं स्वरूपं यस्याः प्रत्यासक्तेः भवति सा प्रत्यासक्तिः सामान्य लक्षण प्रत्यासक्तिः। ज्ञान लक्षण प्रत्यासक्तिः द्वितीया। ज्ञान स्वरूपा प्रत्यासक्तिः। योगज प्रत्यासक्तिर्नाम योगेन जन्यः यः धर्मः पुण्य विशेषः स एव सन्निकर्षः इति अर्थः। सामान्य लक्षण प्रत्यासक्तिः या भवति तस्याः विषये प्रथमं पश्यामः। पूर्वम् अस्माभिरुक्तं धूमत्वेन रूपेण निखिल धूमानां प्रत्यक्षं सामान्य लक्षण प्रत्यासक्त्या भवति। घटत्वेन रूपेण निखिल घटानां प्रत्यक्षं सामान्य लक्षण प्रत्यासक्त्या भवति इति। तद् किंचित् विव्रियते। सामान्यं नाम समानो धर्मः, इंद्रिय संबद्ध विशेष्यक ज्ञान प्रकारीभूतं सामान्यं प्रत्यासक्तिः। इंद्रियेण चक्षुरिंद्रियेण संबद्धः घटः, घट विशेष्यकं ज्ञानम् अयं घटः इति ज्ञानं। तत्र इदं पदेन घटः उल्लिख्यते। घट विशेष्यकं ज्ञानं घटः इति ज्ञानम् अथवा अयं घटः इति ज्ञानं। तादृश ज्ञाने विशेष्यः भवति घटः, प्रकारः भवति घटत्वम्, एवञ्च इंद्रिय संबद्ध विशेष्यक ज्ञान प्रकारीभूतं घटत्वं भवतीति कृत्वा घटत्वेन तेन सन्निकर्षेण तदाश्रयाणां सर्वेषां घटानां प्रत्यक्षं भवति। अतीत अनागत घटानां सन्निकृष्ट विप्रकृष्ट घटानां सर्वेषामपि प्रत्यक्षे घटत्वं सन्निकर्षः इति यावत्। अत्र कश्चन प्रश्नः, यदि घटत्वमेव प्रत्यासक्तिः तदा इंद्रिय संबद्ध विशेष्यक ज्ञानं प्रथमतः जातं, तस्मिन् ज्ञाने प्रकारीभूतं भवति घटत्वं। तच्च घटत्वं यदा इंद्रिय संबद्ध विशेष्यकं ज्ञानं नास्ति तदानीम् अपि भवति इति कृत्वा निखिल घटानां प्रत्यक्षं सामान्य लक्षणा प्रत्यासक्त्या भवतु। इदं तात्पर्यं यत् घटत्वं जातिः, घटत्वं नित्यं भवति। अतः एवञ्च यदा घटस्य ज्ञानं नास्ति तदानीमपि घटत्वस्य विद्यमानत्वात् घटत्वाश्रयाणां घटानां सामान्य लक्षणा प्रत्यासक्त्या प्रत्यक्षं भवतु इति प्रश्नः।
अत्र ते वदन्ति सत्यम अयं प्रश्नः भवितुमर्हति। अतः सामान्य प्रत्यासत्तिर्नाम सामान्य ज्ञानं प्रत्यासत्तिः इत्यर्थः। सामान्य लक्षणा प्रत्यासत्तिः इत्यस्य सामान्य ज्ञानं प्रत्यासत्तिः इत्यर्थः। लक्षण शब्दस्य विषयः अर्थः। सामान्यं लक्षणं विषयः यस्याः सः सामान्य लक्षण प्रत्यासत्तिः नाम सामान्य विषयकं ज्ञानम् इति अर्थः। धूमत्वं घटत्वं पटत्वं वा न प्रत्यासत्तिः, धूमत्वादेः ज्ञानं प्रत्यासत्तिः। यदा धूमत्वादेः ज्ञानं भवति तदानीं धूमत्वाश्रयाणां सर्वेषां प्रत्यक्षं भवति इति। अत्र सामान्य लक्षणा प्रत्यासत्ति विषये इदमपि वक्तव्यं। यदा तावत् चक्षुरिन्द्रियेण प्रत्यक्षे जननीये अपेक्षितानि कारणानि भवन्ति तदानीमेव सामान्य ज्ञानं प्रत्यासत्तिः भवति। अयम् आशयः अंधकारे चक्षुषा प्रत्यक्षं न भवति। अतः चाक्षुष प्रत्यक्षे आलोक संयोगोपि अपेक्षितः। एवंच आलोकादि घटित चक्षुरिंद्रियजन्य प्रत्यक्ष सामग्र्यां सत्यां सामान्य ज्ञानम् अलौकिक प्रत्यासत्तिर्भवति इत्युच्यते। एवं द्वितीया प्रत्यासत्तिः वर्णनीया ज्ञानलक्षणा प्रत्यासत्तिः। ज्ञानलक्षणा प्रत्यासत्ति विषये किंचित विस्तरेण वर्णनीयं वर्तते। यतः ज्ञानलक्षणा प्रत्यासत्तिं बहवः दार्शनिकाः न स्वीकुर्वन्ति। सामान्य लक्षणा प्रत्यासत्तिमपि दीधिधिकारः रघुनाथ शिरोमणिः न स्वीकरोति। आचार्यः गंगेशोपाध्यायः सामान्य लक्षणा प्रत्यासत्तिः अपेक्षिता, अन्यथा घटो नास्ति इति घट सामान्याभाव प्रत्यक्षं न भवति। विशिष्ट ज्ञानं प्रति विशेषण ज्ञानं कारणं। घट सामान्याभाव प्रत्यक्षे प्रतियोगी भूतानां सर्वेषां घटानां ज्ञानम् अपेक्षितम्। घट सामान्याभावो नाम घट विशिष्टः अभावः। प्रतियोगिनां सर्वेषां घटानां ज्ञानं तावत् कस्यापि न भवति। प्रतियोगी विशिष्ट अभाव ज्ञानं प्रति प्रतियोगी ज्ञानं कारणं सर्वेषां घटानां ज्ञानं कस्य भवति, कस्यापि न भवति। तर्हि भूतले घटो नास्ति इति प्रत्यक्षं कथं भवति इति प्रश्नः। सर्वेषां घटानां ज्ञानं तावत् सामान्य लक्षणा प्रत्यासत्या भवति इति ब्रूमः। एवमेव वह्नेः
धूमस्य च व्याप्तिग्रहणं भवति। निखिलवह्नीनां निखिलधूमानां च व्याप्तिग्रहणम् अपेक्षितम्। निखिलधूमानां निखिलवह्नीनां च ज्ञानं विना धूमः वह्निव्याप्तिविशिष्टः इति व्याप्तिज्ञानं न संभवति। तदर्थं सामान्यलक्षणा प्रत्यासक्तिः अपेक्षिता। एवमेव घटस्य उत्पत्तेः प्राक् अत्र घटो भविष्यति इति ज्ञानं भवति। तत्र घटप्रागभावस्य ज्ञानम् इति ब्रूमः। अस्य घटप्रागभावस्य ज्ञानं प्रति घटज्ञानम् अपेक्षितम् उत्पत्स्यमानस्य। उत्पत्स्यमानः घटः तु इदानीं प्रत्यक्षः न भवति। तस्य ज्ञानार्थं सामान्यलक्षणा प्रत्यासक्तिः अपेक्षिता। एवमेव शक्तिग्रहस्थले गोत्वेन रूपेण निखिल गोव्यक्तिषु गोपदशक्तिः गृह्यते इति ब्रूमः। निखिलानां गवां ज्ञानं तावत् सामान्य प्रत्यासक्तिं विना न भवति। एवं रीत्या गंगेशोपाध्यायाः सामान्यलक्षणा प्रत्यासक्तिं उररीकुर्वन्ति। परन्तु अत्र वदन्तीत्यारभ्य सामान्यलक्षणा प्रत्यासक्ति खण्डनं दीधितिकारेण रघुनाथशिरोमणिना कृतम्। तस्य अयमाशयः सामान्यलक्षणा प्रत्यासक्ति किमर्थं स्वीकर्तव्या? सर्वेषां प्रतियोगिनां ज्ञानं विना कथम् अत्यन्ताभावज्ञानं भवति? सर्वेषां गवां ज्ञानाभावे कथं तत्र गोत्वविशिष्टेषु सर्वेषु गोपदशक्तिग्रहः भवति? इत्यादि प्रश्नस्य किं समाधानम् इति चेत् विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणमिति न वयं स्वीकुर्मः, अपि तु विशिष्टवैशिष्ट्यप्रत्यक्षं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणमिति ब्रूमः। गोत्वप्रकारकज्ञानम् अस्ति चेदलं गोत्वविशिष्टेषु सर्वेषु गोपदशक्तिज्ञानं भवितुमर्हति। गोत्वविशिष्ट शक्तं गोपदम् इति शक्तिग्रहं प्रति शक्तिसम्बन्धेन गोत्वविशिष्ट वत् गोपदम् इति वा शक्तिज्ञानं प्रति गोत्वप्रकारकज्ञानम् अस्ति चेदलं पूर्वम् इति रीत्या ते सामान्यलक्षणा प्रत्यासक्तिं खण्डयन्ति। ज्ञानलक्षणा प्रत्यासक्तिस्तु पूर्वमेव उक्तरीत्या ज्ञानस्वरूपा प्रत्यासक्तिः। अयम् आशयः। ज्ञानलक्षणा प्रत्यासक्तिः कुत्र उपयुज्यते इति पश्यामः। इदं रजतम् इति भ्रमः भवति। इदं रजतम् इति भ्रमे इदम् इति शुक्तिशकलम् उल्लिख्यते। तत्र रजतत्वम् आपणस्थे रजते विद्यमानम् भासते। तेन रजतत्वेन चक्षुषः संबंधः नास्ति। संबंधश्चेत् संयुक्त समवायः इति वक्तव्यम्। परन्तु
चक्षुसंयुक्ते शुक्तिशकले रजतत्वं नास्ति तर्हि इदं रजतत्वं चाक्षुष प्रत्यक्षे इदं रजत इति भ्रमे कथं भासते इति प्रश्नः। ज्ञानलक्षण प्रत्यासत्या भासते इति ब्रूमः। अयम् आशयः। पूर्वं रजते एव इदं रजतमिति ज्ञानं जातम्। इदानीं शुक्तिशकलं दृष्टं। भास्वरत्वादि रूपेण कारणेन रजतस्य स्मृतिः भवति। कथमिति चेत् भास्वरत्वादिना रजतविषयकः संस्कारः उद्बुद्धो भवति। उद्बुद्धः अयं संस्कारः रजतस्मृतिं जनयति। इयं रजतस्मृतिरेव ज्ञानलक्षणा प्रत्यासक्तिः इत्युच्यते। ज्ञानस्वरूपा प्रत्यासक्तिः स्मृतिरेव अत्र प्रत्यासक्तिः इति सारम्। एवमेव अनुव्यवसाये घटादि पदार्थः भासते। घटम् अहं जानामि इति अनुव्यवसायः। तस्मिन् अनुव्यवसाये व्यवसायः विषयः। घटः अपि तत्र व्यवसायद्वारा विषयः। घटेन साकं मनसः साक्षात् संबंधः नास्ति। घटविषयक ज्ञानरूपः व्यवसायः एव तत्र ज्ञानलक्षणा प्रत्यासक्तिः भवति। एवं सुरभिचन्दनम् इति प्रत्यक्षं प्रसिद्धम् उदाहरणम्। कश्चित् पुरुषः चन्दनं प्रत्यक्षेण अवगतवान्। तत्र सौरभस्यापि उपलब्धिर्जाता। तदनन्तरं यदा चक्षुषः चन्दनेन संयोगसन्निकर्षो जातः तत्र पूर्वानुभूत सौरभस्य स्मरणेन सुरभिचन्दनम् इति प्रत्यक्षं जायते। तत्र पूर्व अनुभूत सौरभ विषयक स्मरणं ज्ञानलक्षणा प्रत्यासक्तिः इति। अत्र आपणस्थ रजतवृत्ति रजतत्वम् उपनीतं शुक्तिशकले भासते इति नैयायिकानां मतम्। अत्र पक्षत्रयं गङ्गेशोपाध्यायैः उक्तम्। रजतत्वं दोषवशात् पुरोवृत्ति पदार्थे विशेषणतया भाति इति एकः पक्षः। रजतत्वं संस्कारवशात् पुरोवृत्ति पदार्थे विशेषणतया भाति। तृतीयः पक्षः स्मृति सन्निकर्षः इति। अन्यथाख्यातिवादे आचार्यस्य पंक्तिः स्मृति सन्निकर्षः इत्येव, ज्ञानलक्षणा प्रत्यासक्तिः इति न। अयमेव पक्षः ज्ञानलक्षणा प्रत्यासक्ति पक्षः। अत्र भ्रमः असत्यज्ञानम् इति असन्निकृष्टमपि दोषात् भासते इत्याह चिन्तामणिकारः। एवञ्च ज्ञानलक्षणा प्रत्यासक्तिः आवश्यकी इति आगतम्। अत्र पृच्छन्ति ज्ञानलक्षणा प्रत्यासक्तिः यदि स्वीक्रियते तर्हि पर्वतो वह्निमान् इति अनुमितिरपि पृथक् प्रमाणस्य
पर्वतो वह्निमान् इति ज्ञानस्यापि प्रत्यक्षे अंतर्भावः भवतु। देशान्तरीय रजतादेः वर्तमानत्वेपि इन्द्रियेण संबंधः नास्ति। अतः प्रत्यक्ष विषयत्वं नास्ति। देशान्तरीय रजतादिना इन्द्रियस्य लौकिक सन्निकर्षः नास्ति चेदपि अलौकिक सन्निकर्षः ज्ञानरूपः वर्तते इति भवता उच्यते चेत् घटमहं जानामि इति अनुव्यवसाये बाह्य पदार्थस्य घटादेः विषयत्वं व्यवसाय रूप ज्ञान लक्षण प्रत्यासत्या उच्यते चेत् सुरभिचन्दनम् इत्यत्र सौरभादेः भानं ज्ञानलक्षण प्रत्यासत्या उच्यते चेत् एवमेव अभाव प्रत्यक्षे प्रतियोगी अनियोगी प्रभृतीनां ज्ञानलक्षण प्रत्यासत्या भानं स्वीक्रियते चेत् सोऽयम् इति प्रत्यभिज्ञा वर्तते। तस्यां प्रत्यभिज्ञायां तत्तांशस्य सः इति तत्तांशस्य भानं स्मरणरूप ज्ञानलक्षण प्रत्यासत्या स्वीक्रियते चेत् पर्वतो वह्निमान् इति अनिमितौ विषयभूतः यः वह्निः तेनापि साकं ज्ञानलक्षण प्रत्यासत्तिः अस्ति इति कृत्वा पर्वतो वह्निमान् इति अनिमितिरपि पृथक् न स्यात्। पर्वतो वह्निमान् इत्यत्र पर्वतस्तु अनिमितेः प्राधान्येन विषयः नास्ति, वह्निरेव विधेयः। यः तावत् अप्राप्तः स एव विधेयः भवति। अयञ्च वह्निः ज्ञानलक्षण प्रत्यासत्या उपनीतः भास्ति इति प्रश्नः। अत्र मणिकाराणाम् आशयः न च विशिष्टज्ञाने स्वतंत्र विशेषण ज्ञानत्वेन हेतुत्वं गौरवात् इति। धूमवत्वेन वह्निमत्वज्ञानात् वह्निमद्भेदाग्रहः प्राभाकरमतरीत्या अथवा वह्निमत्वग्रहो वा भवतु। अनुमानं कुतः इति प्रश्नः। नाम व्याप्तिज्ञानं भवतु, तथापि अनिमितिः पृथक् न भवतु इति तत्र मणिकारेण पृष्टं। समाधानम् उक्तं विशिष्टज्ञानं प्रति स्वतंत्र विशेषण ज्ञानत्वेन कारणत्वं नोच्यते। नाम ज्ञानलक्षण प्रत्यासत्तिं वयं स्वीकुर्मः, विशिष्टज्ञानं प्रति विशेषणज्ञानस्य कारणत्वम् इति या रीतिः तयैव एतत् सेत्स्यति। पृथक् ज्ञानलक्षण प्रत्यासत्तित्वेन रूपेण ज्ञानलक्षण प्रत्यासत्तेः कारणत्वं नास्ति। तर्हि भवतु पर्वतो वह्निमान् इत्यत्र प्रत्यक्षत्वं स्यात् इति मम प्रश्नः कथं वार्यते इति चेत् एवं वार्यते। यः यत्र विशिष्य पूर्वम् अवगतः सः तत्र संस्कारवशात् यथार्थ प्रत्यक्षे भासते। उदाहरणं सोऽयं देवदत्तः इति प्रत्यभिज्ञा। तत्र देवदत्तः पूर्वं कुत्रचित् दृष्टः। सः देवदत्तः
इदानीं प्रत्यभिज्ञायते सोऽयम् इति। स एव देवदत्तः संस्कारवशात् उपनीयते। संस्कारवशात् उपनीतः सः देवदत्तः इति कृत्वा सोऽयं देवदत्तः इति प्रत्यभिज्ञा स्वीक्रियते। एवमेव सुरभिचन्दनम् इत्यत्रापि तस्यामेव चन्दनव्यक्तौ पूर्वं सौरभम् उपलब्धं चेत् संस्कारवशात् चक्षुषा सुरभिचन्दनम् इति ज्ञानं भवति। अनिमितौ तावत् पर्वते वह्निः विशिष्य पूर्वं न ज्ञातः। यो यत्र विशिष्य इति मणिग्रन्थः, तत्र मथुरानाथ तर्कवागीशाः पक्षीय साध्य प्रत्यक्ष सामग्रीं विनापि व्याप्तेः लौकिक प्रत्यक्षम् आपादयति उच्यते इति अवतरणं कृतम्। एतावता किम् आगतम् इति चेत् पर्वतो वह्निमान् इत्यनुमितिः प्रमान्तरं भवितुमर्हति। पर्वते पूर्वं वह्निः न अवगतः। अयम् आशयः, यद्यपि वह्निः महानसादौ अवगतः, पर्वतीय वह्नि व्यक्तिस्तु पूर्वम् अनवगता। अतः पर्वतो वह्निमान् इत्यनुमितिः अतिरिक्ता प्रमा। किंच विशिष्टबुद्धौ विशेषणज्ञानं कारणमिति कार्यकारणभावः वर्तते। विशेषणज्ञानविधया ज्ञानलक्षणा प्रत्यासक्तिः उपकरोति। यद्यपि विशिष्टवैशिष्ट्यबुद्धिं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् इत्येव कार्यकारणभावः, न तु विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणम् इति कार्यकारणभावः इति केचन आशेरते दीधितिकारादयः। तथापि विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणमिति पक्षः प्रामाणिकः एव बहुभिरङ्गीकृतः। अत्र कश्चन विशेषः, उपनीतं विशेषणतया भाति इति कश्चन नियमः। सुरभिचन्दनम् इत्यत्र सौरभम् उपनीतं विशेषणतया भाति। अत्र पुनः प्रश्नः भवति, मानसं ज्ञानं भवति सुरभिचन्दनम् इति ज्ञानं। तत्र चन्दनं विशेष्यतया भाति उपनीतं। कथम् इति चेत् मानसज्ञाने चन्दनस्यापि उपनीतत्वमेव वक्तव्यं चन्दनस्य बाह्यत्वात्। तत्र का गतिः, उपनीतं विशेषणतयैव भासते इत्युच्यते किल इति चेत् तत्र आकारः कः? सुरभिचन्दनम् इत्येव आकारः नास्ति। सुरभिचन्दनम् इति ज्ञानवान् अहम्, सुरभिचन्दनम् इति ज्ञानवान् अहम् इति। तत्र ज्ञानांशे चन्दनं विशेषणमेव भवति इति। केचित्तु ज्ञानलक्षणा यदि न स्वीक्रियते तदा वह्निव्याप्य धूमवान् इति विशिष्टपरामर्शः न भवति। व्याप्त्यंशे सन्निकर्षाभावात् अतः ज्ञानलक्षणा अवश्यं स्वीकर्तव्या इति वदन्ति। अत्र कश्चन प्रश्नः,
ज्ञानलक्षणा प्रत्यासक्तिः नैयायिकैः स्वीक्रियते इत्युच्यते। मणिकारेण कंठतः इयं प्रत्यासक्तिः उक्ता वा इति चेत् अन्यथाख्यातिवादे अयं मणिग्रन्थः न च रजतत्वप्रत्यक्षे संयुक्तसमवायस्य प्रत्यासक्तित्वेन हेतुत्वात् तं विना न तदिति वाच्यम्। तद्विशिष्टज्ञाने विशेषणज्ञान उपक्षीणत्वेन तस्य अहेतुत्वात् अस्य अयम् आशयः। इदं रजतम् इति प्रत्यक्षम्। तत्र रजतत्व प्रत्यक्षे संयुक्त समवायः सन्निकर्षः भवति। सामान्यतः लौकिक सन्निकर्षस्थले शुक्तिरजतस्थले संयुक्त समवायः वक्तुं न शक्यते। सः संयुक्त समवायः नास्ति किल इति प्रश्नः। समाधत्ते आचार्यः संयुक्त समवायः विशेषण प्रत्यक्षे कारणमिति केन उक्तम्? संयुक्त समवायः रजतत्व ज्ञाने कारणं, तत्र उपक्षीणं रजतत्व ज्ञानमेव विशिष्ट प्रत्यक्षे कारणम्। अयम् आशयः। सत्य रजतस्थले इदं रजतम् इति प्रत्यक्षेपि रजतत्व ज्ञानमेव कारणं, संयुक्त समवायः न कारणं। संयुक्त समवायः अन्यथा सिद्धः। विशेषण ज्ञानमेव कारणं विशिष्ट ज्ञानं प्रति। एवञ्च अन्यथाख्यातिवादे विशेषण ज्ञानम् अस्ति इति तत्र प्रतिपादितं। तेन विशेषण ज्ञानं प्रत्यासक्तिः इति आचार्यस्य अभिमतिः ज्ञायते। पुनः प्रश्नः। ज्ञानलक्षणा प्रत्यासक्तिः इदं रजतमिति भ्रमस्थले स्वीकर्तुं न शक्यते। कुतः? ज्ञानलक्षणा प्रत्यासक्तिः स्वीक्रियते चेत् रजतं पश्यामि इति अनुभवः बाधितः स्यात्। इदं रजतमिति भ्रमानन्तरं लोकाः प्रतीयन्ति किमिति? इदं रजतं पश्यामि इति। सुरभिचन्दनम् इति अनुभवानन्तरं सौरभं पश्यामि इति अनुभवः नास्ति। परन्तु भ्रमस्थले रजतं पश्यामि इति अनुभवः वर्तते किल। अतः भ्रमस्थले ज्ञानलक्षणा प्रत्यासक्तिः न स्वीकार्या इति प्रश्नः। तत्र समाधानम् उच्यते। रजतं पश्यामि इति अनुभवः प्रत्यक्षत्वांशे भ्रमः एव। वस्तुतः रजतांशस्य प्रत्यक्षं लौकिकं नास्ति। वस्तुतः रजतं पश्यामि इति अनुभवः एव अप्रामाणिकः। इदं रजतत्वेन पश्यामि इत्येव अनुभवः स्वीकर्तव्यः इति। इदं तात्पर्यं। रजतं पश्यामि इति अनुभवः अस्ति चेत् नैयायिकमते रजतत्वविशिष्टविषयकदर्शनं विषयः इति वक्तुं न शक्यते। शुक्तिशकलस्य पुरोवृत्तित्वात् तस्यै विषयत्वात् तस्य रजतत्वविशिष्टत्व अभावात्। यदि रजतत्वप्रकारक पदार्थविशेष्यकदर्शनं विषयः तर्हि का अनुपत्तिः? रजतत्वप्रकारक पदार्थ विषयक अनुभवस्तु अस्त्येव। तत्र रजतत्वांशे स्मृतिः अस्ति चेदपि शुक्तिशकलांशे प्रत्यक्षाख्यस्य अनुभवस्य सत्वात्। एवञ्च सति ज्ञानलक्षणा प्रत्यासक्तिः रजतत्वभासिका इति कथं वक्तुं शक्यते इति प्रश्नः पुनः तिष्ठति। कः आशयः पृष्टुः? रजतं पश्यामि इत्यनुभवः न स्वीक्रियते।
सौरभं पश्यामीति अनुभवः न स्वीक्रियते, इह रजतत्वं पश्यामीति अनुभवः वर्तते, इह सौरभं पश्यामीति अनुभवः नास्ति। तर्हि ज्ञानलक्षणा प्रत्यासत्या रजतत्वं भाति इत्युक्तौ रजतत्वं तावत् विशेष्यतया भाति, उपनीतं विशेषणतया भाति इत्येव अस्ति किल इत्यादिकम् अत्र पृच्छ्यते। तत्रापि समाधानम् इह रजतत्वं पश्यामीत्यनुभवः नास्ति, पूर्वोक्तरीत्या इदं रजतत्वेन अद्राक्षम् अन्वभूवम् इत्येव अनुभवः इति। तर्हि पुनः प्रश्नः अत्र क्रियते, निर्विकल्पकं ज्ञानलक्षणा प्रत्यासत्तिर्भवति वा न वा इति। केचन निर्विकल्पकस्य ज्ञानलक्षणा प्रत्यासत्तित्वं न स्वीकुर्वन्ति, यतः निर्विकल्पकं यदि उपनायकं भवति तदा तस्यापि प्रत्यक्ष विषयत्वं स्यात् इति। अत्र ज्ञानलक्षणा प्रत्यासत्ति विषये अन्तिमं प्रश्नं प्रतिपादयामि। इन्द्रियेण सह अनुमेयस्य वह्नेः ज्ञानलक्षणा प्रत्यासत्तिर्वर्तते, अतः प्रत्यक्षमेव भवतु इति प्रश्ने अस्माभिः किं समाधानम् उक्तं? पर्वतीयवह्निव्यक्तिः पूर्वं न गृहीता, अतः ज्ञानलक्षणा प्रत्यासत्तिस्तत्र न प्रभवति इति। परन्तु प्रश्नः वर्तते, नैयायिकाः सिद्ध्यतः वह्नेः महानसीयत्वे लाघवम् इति वदन्ति। एतादृश लाघवज्ञानवशात् पर्वतो वह्निमान् इति इत्यत्र महानसीयवह्निरेव सिद्ध्यति इति नैयायिकानाम् आशयः। महानसीय त्वविशिष्टवह्निः सिद्ध्यतीति नोच्यते। वह्नित्वेन रूपेण धूमत्वेन रूपेण ययोः वह्निधूमयोः व्याप्तिः गृहीता, तत्र अन्यतरः वह्निः पर्वते अस्ति इत्यर्थः। एवञ्च पूर्वम् अगृहीतोऽपि वह्निः पर्वते अनिमितो विषयः इति नैयायिकेन उच्यते किल। तद्वत् पूर्वम् अगृहीता वह्निव्यक्तिः ज्ञानलक्षणा प्रत्यासत्या पर्वते प्रत्यक्षस्य विषया भवतु, अनुमितिस्थानीये प्रत्यक्षे विषया भवतु इति प्रश्नः कर्तुं न शक्यते। तत्र वह्नित्वेन रूपेण वह्निः पूर्वं गृहीतः एव भवति। ज्ञानलक्षणा प्रत्यासत्तिः कुतः तत्र न भवति इति चेत् तद्व्यक्तित्वेन रूपेण सा व्यक्तिः न गृहीता, अथवा विशिष्य वह्निव्यक्तिः पूर्वं न गृहीता इत्यतः ज्ञानलक्षणा प्रत्यासत्तिर्न भवति इति वदामः। वह्नित्वेन रूपेण सामान्यतः वह्निः सिद्ध्यति इति नैयायिकानाम् आशयः। विशिष्य वह्निः तत्र पूर्वम् असिद्धः इति कृत्वा ज्ञानलक्षणा प्रत्यासत्तिः नास्ति इति ब्रूमः। अयं नियमस्तु अस्ति
या व्यक्ति पूर्वं गृहीता तद्व्यक्ति विषयक ज्ञानं तद्व्यक्ति विशेषणक प्रत्यक्षे प्रत्यासक्तिः इति तथा निर्बन्धः नास्ति इति न वक्तव्यम्। अन्यथा निर्बन्धः नास्ति इति वक्तुरभिप्रायः कः? पर्वते दृष्टे धूमे वह्निव्याप्तिः कथं विशेषणतया परामर्शे भासते इति पूर्वपक्षः कर्तुं शक्यते। एवञ्च अयं निर्बन्धः नास्ति, प्रत्यक्षे तावत् तद्व्यक्तिः एव पूर्वं गृहीता विशेषणतया भाति इति। तत्र समाधानम् उच्यते अयं नियमः अस्ति। वह्निव्याप्तिः सर्वेषु धूमेषु पूर्वं गृहीता, धूमत्वेन रूपेण उपस्थितेषु सर्वेषु धूमेषु पूर्वं वह्निव्याप्तिर्गृहीता, अस्मिन् पर्वतीय धूमेपि गृहीता। अतः पर्वतीय धूमे वह्निव्याप्तिः विशेषणतया भात्येव, कापि अनुपत्तिः नास्ति ज्ञानलक्षणा प्रत्यासत्या। तत्र वह्निव्याप्य धूमवान् पर्वतः इति विशिष्ट परामर्शः प्रत्यक्ष रूपः भवितुम् अर्हति। परन्तु इदमपि अस्माभिः द्रष्टव्यं, विशिष्ट वैशिष्ट्य ज्ञानं प्रति विशेषतावच्छेदक प्रकारक ज्ञानं कारणं, न तु विशिष्ट ज्ञानं प्रति विशेषण ज्ञानं कारणम् इति विधितिकाराः आशेरते। तेषां मते विशिष्ट ज्ञानं प्रति विशेषण ज्ञानस्य कारणत्वाभावात् ज्ञानलक्षणा प्रत्यासक्तिः उपपादयितुं न शक्यते इति प्रश्नः भवेदेव। तत्र समाधानं विशिष्ट ज्ञानं प्रति विशेषण ज्ञानं कारणमिति स्वीकर्तव्यमेव। यदि ते न स्वीकुर्वन्ति तेषां मते ज्ञानलक्षणा प्रत्यासक्तिर्मास्तु। विशिष्ट ज्ञानं प्रति विशेषण ज्ञानं कारणम् एव इति अयं विषयः न्यायकौस्तुभे प्रत्यक्ष खंडे विस्तरेण उपपादितः वर्तते। एवञ्च ज्ञानलक्षणा प्रत्यासक्तिः मणिकारेण अभ्युपगता, तत्र दोषः नास्ति इति फलति। आचार्याः नागेशभट्टाः ज्ञानलक्षणा प्रत्यासक्तिं न स्वीकुर्वन्ति। लघुमञ्जूषायां तैः ज्ञानलक्षणा प्रत्यासक्तेः अस्वीकारः उक्तः, परन्तु तेपि तत्स्थाने संस्कारं स्वीकुर्वन्ति। स्मृतिः ज्ञानलक्षणा प्रत्यासक्तिः इति उच्यते। कुत्रचित् स्मृतिभिन्नः अनुभवोऽपि ज्ञानलक्षणा प्रत्यासक्तिः भवति अनुव्यवसायस्थले घटादीनां प्रत्यक्षे, परन्तु संस्कारस्य यदि प्रत्यासक्तित्वं स्वीक्रियते, कारणत्वं स्वीक्रियते, तर्हि ज्ञानलक्षणा प्रत्यासक्तिः अङ्गीकृते इव इति आशयः। एतावत् ज्ञानलक्षणा प्रत्यासक्तिविषये किञ्चित् निरूपितम्। एतदनन्तरं योगज प्रत्यासक्तिविषये उच्यते। योगज प्रत्यासक्तिर्नाम योगेन जायमानः पुण्यविशेषः एव। योगिनस्तु अतीतम् अनागतं दूरस्थं समीपस्थं सर्वं साक्षात् कुर्वन्ति योगमहिम्ना इति वयं वदामः किल। योगमहिमा नाम कः? पुण्यविशेषः एव। बौद्धाः अपि वदन्ति बुद्धः चक्षुषा सर्वं जानाति इति वदन्ति। चक्षुषा योगिनः सर्वं पश्यन्ति। कथं पश्यन्ति इति चेत् पुण्यद्वारा पश्यन्ति। तदेव पुण्यं तेषां सन्निकर्षः।
इति उच्यते। तत्र योगिनः द्विविधाः भवन्ति, युक्तः युञ्जानः इति भेदेन। चिंता सहकारेण यः योगी पुण्यवशात् अतीत अनागतादिकं पश्यति सः योगी युञ्जानः। युक्तस्तु चिंतां विनैव सर्वं योगमहिम्ना पुण्यविशेषेण पश्यति इति तत्र स्वीक्रियते। एवं त्रिविधः अलौकिकसन्निकर्षः नैयायिकमते उक्तः प्रतिपादितः। तत्र अलौकिकसन्निकर्षः येषां मते न स्वीकृतः तेषां मतेपि तत्स्थाने किञ्चित् वक्तव्यम्। अयं विषयः ग्रन्थेषु सुदृढपरामर्शेन ज्ञातुं शक्यते। अस्माभिः संक्षेपेण केचन अंशाः उक्ताः इति अनेन अहं विरमामि। श्वः अन्यथाख्याति विषये उच्यते।